प्रिय छात्रों, हम पिछली बार देखे थे सोमम राजानम अवसेग्नि मनवार भामहे इस मंत्र का व्याख्यान। पुनः हर्यमणम बृहस्पति इंद्रम दानाय चोदय वाचम विष्णु सरस्वती सवितारं च वाजिनं स्वाहा इस मंत्र का भी व्याख्यान हम पिछली बार देखे थे। तो अब हम आगे बढ़ते हैं। इदानीम् अस्माभिः कंडिकायाम् अस्याम् यः मंत्रः वर्तते तदिदानीं पश्यामः। तदित्थं वर्तते अग्ने अच्छावदेहनः प्रतिनः सुमना भव प्रणो यच्छसः सृजित् त्वं हि धनदा असि स्वाहा। अस्य पदविभागोऽपि अधः दत्तः वर्तते। तदित्थं अग्ने अच्छ वद इह नः प्रति नः सुमनाः भव प्र नः यच्छ सः सृजित् त्वं हि धनदा असि स्वाहा इत्थं वर्तते। अस्तु, व्याख्या विषये पश्यामः। पूर्वं मया उक्तमेव अस्य मन्त्रस्य कुत्र विनियोगः, किं करणीयम् इत्यादि सर्वम् अस्माभिः दृष्टमेव। अतः तद्विषये पुनः न प्रवर्तामहे। सप्तवाचप्रसवीयानि जुहोति इत्यादि विषये पुनः वयं न गच्छामः। व्याख्याम् इदानीमेव पश्यामः। हे अग्ने, अत्र यः अग्निः पुरतः विद्यमानः वर्तते तं प्रार्थयति यजमानः। हे अग्ने, अस्मिन् कर्मणि नः अस्माकम् आभिमुख्येन अच्छावद। अच्छावद नाम हितं वद, यतोहि पुरोहितः खलु अग्निः पुरोहितः, पुरः हितं वदति इति। अतः अग्निं प्रार्थयति यजमानः, हे अग्ने, अस्मिन् कर्मणि अच्छा वद, अर्थात अस्माकं आभिमुख्येन हितं ब्रूहि, अस्माकं हितं ब्रूहि। अत्र अवगच्छन्तु, अग्ने अच्छा इति दीर्घ युक्तः शब्दः वर्तते अच्छा इति संहितायां, किञ्च पदपाठकाले अच्छ इति ह्रस्वयुक्तः एव भवति। अच्छा इति संहितायां निपातस्य च इति सूत्रेण दीर्घः संहितायामेव, अन्यत्र नास्ति इति किञ्चिदिदम् अवगच्छन्तु। अस्तु, अग्रे गच्छामः। अस्माकं प्रति करुणार्द्रचित्तो भव इति वदति। करुणार्द्रचित्तो नाम दयाभावः अस्माकं प्रति तव सर्वदा अस्तु, यतोहि वयम् अग्निदेवस्य भक्ताः, भक्तान् प्रति देवः सर्वदा करुणार्द्रचित्तो भवतु इति तमेव अग्निमः वयं प्रार्थयामः। हे सहस्रजित्, पुनः मन्त्रे सहस्रजित् इति पदं वर्तते, तत् पश्यतु। सहस्रजित्, सहस्रजित् नाम सहस्रस्य वसुनः, अर्थात् सहस्रसङ्ख्याकानां। सहस्रं नाम अत्र सहस्रम् इति केवलं लक्षणमात्रमेव। बहुधनस्य जेता अयम् अग्निः। अतः सहस्राणां धनानां धनस्य जेता वर्तते अयम् अग्निः, अतः सहस्रजित्। उत इत्थमपि कथितुं शक्यते, यतः अग्निः सहस्राणां योधानां जेता इत्यपि कथितुं शक्यते। उभयथापि अर्थः महीधरेण आचार्येण दर्शितः वर्तते। अतः यस्मात् त्वं स्वभावतः एव धनस्य दाता असि, अत एव भवन्तं वयं प्रार्थयामहे। यतोहि तदुक्तं किल, स्मृतावपि उक्तमेव, श्रियमिच्छेत् कुताशनात् इति। कुताशनात् अग्नेः सकाशात् श्रियम्, अर्थात् भूतिम् इच्छेत् किल, तदेव तदपि स्मृतावपि अस्य कथनस्यापि मूलं वेद एव इति अस्माभिः अत्र ज्ञातुं शक्यते। उच्यते किल धनदा असि भवान्, अर्थात् हे अग्ने, भवान् स्वभावतः एव धनप्रदाता असि, अत एव नः अस्माकं कृते यच्छ, किं यच्छ, धनं यच्छ। यतः स्वभावतः दातृतमः अग्निः वर्तते, अतः स्वभावतः एव दाता अस्ति, अतः मह्यं धनं यच्छ इति तम् अग्निं वयं प्रार्थयामहे। इत्थं अस्याः ऋचः
अर्थः अस्माभिः दृष्टः। तदग्रे इदं वर्तते किमिति प्रणोयच्छत्वर्यमा प्रपोषा प्रबृहस्पतिः प्रवाग् देवी ददातु न स्वाहा इति पदविभागोऽपि द्रष्टुं शक्यते। तदपि पश्यामः यथा तथम् प्रणः यच्छतु अर्यमा प्र पूषा प्र बृहस्पतिः प्र वाक् देवी ददातु नः स्वाहा। अस्तु अर्यमा नाम सूर्यः अस्माकं कृते प्रयच्छतु किं केवलं अर्यमा इति न पूषा बृहस्पतिः वाग्देवी एते सर्वे देवाः अस्माकं कृते प्रयच्छतु प्रकर्षेण यच्छतु किं यच्छतु अस्मभ्यं धनादि गुणं अर्थात् अस्य धनादि युक्तं ऐश्वर्यं अस्माकं कृते यच्छतु इति प्रार्थ्यते। स्पष्टः वर्तते अस्य अर्थः प्रणः यच्छतु अर्यमा प्रपूषा प्रबृहस्पतिः प्रवाग्देवी ददातु नः प्रयच्छतु इति सर्वत्र अन्वेति इदं तु सर्वैः विदितमेव। अतः कः अर्थः फलितः अर्यमा पूषा बृहस्पतिः वाग्देवी च एते सर्वे देवाः अस्माकं कृते यच्छतु किं यच्छतु धनं यच्छतु तेभ्यः आहुतिः अस्माभिः दीयते यजमानेन उत अध्वर्युणा यजमानपक्षे अध्वर्युणा स्वाहा इदं हविः दीयते इति अस्माभिः दृष्टम्। अस्मिन् प्रसंगे अस्माभिः किं किं दृष्टम् इति एकवारं पश्यामः। सोमं राजानम् इति मन्त्रार्थं पुनः अर्यमणं बृहस्पतिम् इति मन्त्रस्य अर्थः पुनः अग्ने अच्छावदेहन प्रतिनस्तुमना भव इत्यस्य मन्त्रस्य अर्थः पुनः प्रणोयच्छत्वर्यमा प्रपूषा प्रबृहस्पतिः इति इदानीमेव अस्माभिः यद्दृष्टं तद् इत्थम् अस्माभिः मन्त्रचतुष्टयस्य वाजप्रसवीय होमस्य मन्त्रार्थाः अस्माभिः दृष्टाः। अस्तु अग्रिमे पर्याये इतोपि मुख्यांशान् स्वीकृत्य तद्विषये पश्यामः। अस्तु।